सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द इति श्रीमद्भागवतमहापुराणं 4வது स्कन्दम् अथ षोडशोऽध्यायः। मैत्रेय उवाच इति ब्रुवाणं नृपतिं गायका मुनिचोदिताः तुष्टुवुस्तुष्टमनसः तद्वाघमृतसेवया नालं वयं ते महिमानुवर्णने यो देववर्यो अवततारमायया वीणाङ्गजातस्य च पौरुषान्निते वाचस्पतीनामपि बभ्रमुर्धियः अताप्युदारश्रवसः पृतोर्हरेः कलावतारस्य कथामृतादृताः यतोपदेशं मुनिभिः प्रचोदिताः श्लाघ्यानि कर्माणि वयं वितन्महि येष धर्मभृतां श्रेष्ठो लोकं धर्मीनुवर्तयन् गोप्ता च धर्मसेतूनां शास्ता तत्परिपन्थिनाम् येष वै लोकपालानां बिभर्त्येकस्तनौ तनुः काले काले यथा भागं लोकयोर्वुभयोर्हितं वसुकालवुपादत्ते काले चायं विमुञ्चति समः सर्वेषु भूतेषु प्रतपन् सूर्यवद्विभुः तितिक्षत्यक्रमं वैन्यः उपर्याक्रमतामपि भूतानां करुणः शश्वधे आर्तानां क्षितिवृत्तिमान् देवे वर्षत्यसौ देवो नरदेव वपुर्हरिः कृच्छ्रप्राणः प्रजाहि एष रक्षिष्यत्यञ्जसेन्द्रवत् आप्याययत्न्यसौ लोकं वदनामृतमूर्तिना सानुरागावलोकेन विशदस्मितचारुणा अव्यक्तवर्त्मैष निगूढकार्यो गम्भीरवेदा उपगुप्तवित्तः अनन्तमाहात्म्यगुणैकधामा पृथुः प्रचेता इव संवृतात्मा दुरासदो दुर्विषहः आसन्नोऽपि विधूरवत् नैवाभिभवितुं शक्यो वेनारण्युत्थितो नलः अन्तर्बहिश्च भूतानां पश्यन् कर्माणि चारणैः उदासीन इवाध्यक्षो वायुरात्मेव देहिनां नादण्ड्यं दण्डयत्येष सुतम् आत्मद्विषामपि दण्डयत्यात्मजमपि दण्ड्यं धर्मपते स्थितः अस्या प्रतिहतं चक्रं पृथोरामानसाचलात् वर्तते भगवानर्को यावत्तपति गोगणैः रञ्जयिष्यति यल्लोकम् अयम् आत्मविचेष्टितैः अतामुमाहुराजानं मनोरञ्जनकैः प्रजाः दृढव्रतः सत्यसन्धो ब्रह्मण्यो वृद्धसेवकः शरण्यः सर्वभूतानां मानदो दीनवत्सलः मातृभक्तिः परस्त्रीषु पत्न्यामर्धैवात्मनः प्रजासु पितृवत्स्निग्धः किङ्करो ब्रह्मवादिनां देहिनामात्मवत्प्रेष्ठः सुहृदां नन्दिवर्धनः मुक्तसङ्गप्रसङ्गोऽयं दण्डपाणिरसाधुषु अयं तु साक्षात् भगवान् स्त्रियधीशः कूटस्थात्मा कलयावतीर्णः यस्मिन्न विद्यारचितं निरर्थकं पश्यन्ति नानात्वमपि प्रतीतम् अयं भुवो मण्डलमोदयाद्रेः
गोप्तैकवीरो नरदेवनाथः आस्ताय जैत्रं रतमातचापः पर्यस्यति दक्षिणतो यतार्कः अस्मै नृपाल्लाः किल तत्र तत्र बलिं हरिष्यन्ति स लोकपालाः मंस्यन्त येषां स्त्रियादिराजं चक्रायुधं तद्ध्यश उद्धरन्त्यः अयं महीं घां दुदुहेधिराजः प्रजापतिर्वृत्तिकरः प्रजानां यो लीलयाद्रीन् स्वशरासकोट्या बिन्दन् समां कामकरोध्यतेन्द्रः विस्फूर्जयन्नाजगवं धनुस्वयं यदाचरत् क्ष्मामविषह्यमाजौ तथा निलिल्युर्दिशि दिश्य सन्तो लाङ्गूलमुद्यम्य यथा मृगेन्द्रः येषोऽश्वमेधान् शतमाजहार सरस्वती प्रादुरभावि यत्र अहारशीध्यस्य हयं पुरन्दरः शतक्रतुश्चरमे वर्तमाने येष स्वसद्मोपवने समेत्य सनत्कुमारं भगवन्तम् एकम् आराध्य भक्त्या लभतामलं तत् ज्ञानं यतो ब्रह्म परं विदन्ति तत्र तत्र किरस्तास्ताः इति विश्रुतविक्रमः श्रोष्यत्यात्माश्रिताघाताः पृथुः पृथुपराक्रमः दिशो विजित्या प्रतिरुद्धचक्रः स्वतेजसोत्पाटितलोकशल्यः सुरासुरेन्द्रैर्वुपगीयमान महानुभावो भविता पतिर्भुवः। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे षोडशोऽध्यायः।